नमो नमो मित्रवर्गाः। यः ऊनविंशे पाठे अतोयेयः इति सूत्रस्था या पंक्तिः तस्याः व्याख्यानं प्रारब्धमेवासीत्। तत्र यान्त्रिकेण व्यवधानेन पाठः मध्ये एव अवरुद्धः। अतः अद्य पुनः अतोयेयः इति सूत्रस्था पंक्तिः व्याख्यायते। तत्र पंक्तिरस्ति सार्वधातुके किं चिकीर्ष्यात्। प्रश्नः अस्ति, उत्तरम् अस्ति। सार्वधातुके किम् इति प्रश्नः, तस्य चिकीर्ष्यात् इति उत्तरम् अस्ति। कः अस्य भावः? प्रश्नस्य भावः अयम् यत् रुदादिभ्यः सार्वधातुके इति सूत्रात् सार्वधातुकपदानुवृत्तिः अत्र किमर्थः? सार्वधातुक शब्देन किं क्रियते? आर्धधातुकस्य व्यावृत्तिः क्रियते। आर्धधातुक संज्ञकः यः आशीर्लिङ्, तत्र या इत्यस्य स्थाने यादेशो मा भूत्। एतदर्थं सार्वधातुक पदस्य अनुवृत्तिरस्ति। परन्तु विचारणीयं यत् आर्धधातुके आशीर्लिङ्गि कुत्रापि या इत्यस्य स्थाने यादेशस्य प्राप्तिरेव नास्ति। भूधातोः आशीर्लिङ्गि रूपं भूयात्, अदधातोः अद्यात्, हुधातोः हूयात्, दिवधातोः दीव्यात्, तनधातोः तन्यात्, क्रीधातोः क्रियात्। एतादृशेषु आशीर्लिङ्गः प्रयोगेषु कुत्रापि अकारात् परः या शब्दः नास्ति। अकारात् परत्वाद् भावादेव, अतः परत्वाभावादेव आशीर्लिङ्गी या इत्यस्य स्थाने यादेशः प्राप्तो न भवति। तर्हि किमर्थम् आर्धधातुक लिङ्गः व्यावृत्त्यर्थं सार्वधातुक पदानुवृत्तिः अत्र कृता? अयं प्रश्नः अस्ति। सार्वधातुके किम्? तस्य प्रश्नस्य उत्तरम् अस्ति चिकीर्ष्यात्। डुक्रियङ्करणे इति क्रीधातोः इच्छायाम् अर्थे सनि प्रत्यये कृते कर्तुम् इच्छति चिकीर्षति। सनि प्रत्यये कृते सन्नन्तो धातुः सम्पद्यते चिकीर्ष इति। तस्मात् सन्नन्तात् चिकीर्ष इति धातोः आशीर्लिङ्गि चिकीर्ष्यात् इति रूपम् अस्ति। अत्र चिकीर्ष या त अस्याम् अवस्थायाम् अकारः वर्तते। चिकीर्ष इति धातोः अन्तः, तस्मात् परः या शब्दः अस्ति, तस्य या इत्यस्य स्थाने यादेशः प्राप्नुयात् यदि सार्वधातुक पदानुवृत्तिः न क्रियेत। तत्र यादेशो मा भूत्। तदर्थं सार्वधातुक पदानुवृत्तिः कृता, तेन आर्धधातुक लकारस्य व्यावृत्तिर्भवति। अतः चिकीर्ष्यात् इति प्रयोगे आर्धधातुके आशीर्लिङ्गि अकारात् परत्वे सत्यपि या शब्दस्य स्थाने यादेशो न भवति, अपितु अकारस्य अतो लोपः इत्यनेन लोपो भवति। लोपे कृते सति
चिकीर्ष्यात् इति रूपम सिद्ध्यति। अतः सार्वधातुक पदानुवृत्ति ही अपेक्ष्यते। सार्वधातुके इत्यस्य अनुवृत्तिं विधाय विभक्ति विपरिणामं कृत्वा अवयव विभाव संबंधे षष्ठीम् आश्रित्य अयम् अर्थः कृतः सार्वधातुका वयवस्य या इत्यस्य इयम्। अत्रैव अग्रे पंक्तिरस्ति मध्ये पवादन्यायेन हि अतो लोप एव बाध्येत भवेत् इत्यादौ तु परत्वात् दीर्घः स्यात्। पुनः प्रश्नः उपस्थितो भवति यत् चिकीर्ष या त इत्यत्र अतोययः इति सूत्रे सार्वधातुक पदस्य अनुवृत्तौ असत्यां यादेशः प्राप्तो भविष्यति, किन्तु तम यादेशं बाधित्वा नित्यत्वात् अतो लोपः इत्यनेन अकारस्य लोप एव पूर्वं भविष्यति। अकार लोपो नित्यः, यतो हि यादेशे कृते अपि प्रवर्तितुं शक्यते, यादेशे अकृते अपि। अतः नित्यत्वात् अनित्यं यादेशं बाधित्वा यादेशस्तु अनित्यः, यतो हि अकार लोपे कृते सति अकारात् परत्वाभावात् यादेशस्य प्राप्तिर् नास्ति। अतः अनित्यं यादेशं बाधित्वा नित्यत्वात् पूर्वम् अतो लोपः इत्यनेन अकारस्य लोप एव भविष्यति। ततः अकारात् परत्वाभावात् यादेश प्राप्तिर् नास्ति। अतः पुनः अयं प्रश्नः समुपस्थितः एव किमर्थं सार्वधातुक पदानुवृत्तिः। प्रश्नम् इमं समाधातुम् इयं पंक्तिरुक्ता मध्ये पवादन न्यायेन हि अतो लोप एव बाध्येत। अस्य आशयः अयमस्ति, यदि सार्वधातुक पदानुवृत्तिः न क्रियते तर्हि किं भविष्यति? चिकीर्ष या त इत्यत्र अकारात् परत्वात् या इत्यस्य यादेशः अपि प्राप्नोति, किंच अतो लोपः इति अकार लोपोपि प्राप्नोति। एवमेव भूधातोः विधिलिंगी भव या त इत्यस्यां स्थितौ भव इति शब्दस्य यह अन्त्यः अकारः तस्य अतो दीर्घो यहि इति दीर्घः प्राप्नोति, किंच या इत्यस्य यादेशोपि प्राप्नोति। तत्र अस्यां स्थितौ यदि चिकीर्ष या त इत्यत्र अतो लोपः इति अकार लोपः स्यात्, भव या त इत्यत्र अकारस्य अतो दीर्घो ययि इति दीर्घः स्यात्, तर्हि कुत्रापि अतः परत्वाभावात् यादेशस्य प्राप्तिर् न भविष्यति। अतः यादेशः अनवकाशो भविष्यति। अनवकाशो विधि रपवादो भवति। अतः अयं यादेशः अपवादः। अपवादश्चेत् कस्य अपवादः स्वीकर्तव्यः? अतो लोपः इत्यस्य वा अतो दीर्घो ययि इत्यस्य वा? बाध्य सामान्य चिंतायाम् अन्यतरस्मिन् बाध्ये सति कस्य अयं बाधकः भविष्यति इति विचारो विधेयः।
तत्र परिभाषा उपस्थिता भवति मध्ये पवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान्। अत्र अतो येयः इति सूत्रं मध्ये वर्तते अतो लोपः इत्यस्य अतो दीर्घो ययि इत्यस्य च मध्ये वर्तते। कथम्? अतो लोपः इति सूत्रं षष्ठाध्याये वर्तते, षष्ठं वर्तते। अतो दीर्घो ययि इति सूत्रं सप्तमाध्याये तृतीय पादे वर्तते, तृतीय पादे। अतो दीर्घो ययि इति सूत्रम्। अतो येयः इति सूत्रं सप्तमाध्याये द्वितीय पादे वर्तते। पूर्वम् अस्ति अतो लोपः, परम् अस्ति अतो दीर्घो ययि, उभयोः मध्ये वर्तते अतो येयः इति सूत्रम्। अतः अयं मध्ये स्थितः अपवादः अस्ति। मध्ये अपवादश्च कं बाधते? पूर्वं बाधते, न तु उत्तरम्। अतः मध्येपवाद न्यायेन अतो येयः इति अपवाद विधिः पूर्वम् अतो लोपः इति सूत्रम् एव बाधेत, न तु परम् अतो दीर्घो ययि इति सूत्रम्। अतो येयः इति अपवादतया अतो लोपः इति सूत्रं बाधेत। तस्मात् भवद्भिः यदुक्तं यादेशं बाधित्वा नित्यत्वात् अतो लोपो भविष्यति तन्न उपयुक्तं। यतोहि नित्यम् अपि अतो लोपः इति शास्त्रं बाधित्वा अपवादत्वात् अतो येयः इत्यनेन यादेशः प्राप्तो भविष्यति। कुत्र? चिकीर्षयात् इत्यत्र। तत्र यादेशः इष्टो नास्ति, यादेशस्य अविषयः सः प्रयोगः, तत्र तु यादेशः प्राप्तो भविष्यति। यत्र यादेशः इष्टः कुत्र? भव यात इत्यत्र, तत्र यादेशो न भविष्यति, अपितु अतो दीर्घो ययि इत्यनेन परत्वात् दीर्घो भविष्यति। यतोहि तस्य अपवादः नास्ति अतो येयः। तत्रापि दीर्घे कृते भवा या त इत्येवं रूपं स्यात्। ततः अतः परत्वाभावात् दीर्घे कृते अतः परो या न भविष्यति, अतः अतः परत्वाभावात् तत्र यादेशो न भविष्यति। एतेन किं जातं? चिकीर्ष्यात् इत्यत्र भवेत् इत्यत्र च उभयत्रापि दोषः संजातः। यत्र यादेशः न इष्टः तत्र यादेश प्राप्तिः चिकीर्ष्यात् इत्यत्र, यत्र यादेशः इष्टः तत्र यादेशस्य अप्राप्तिः। यादेशं बाधित्वा दीर्घे कृते सति यादेशो न भवितुम् अर्हति। एवं च एकत्र अतिव्याप्तिः चिकीर्ष्यात् इत्यत्र, अन्यत्र च अव्याप्तिः भवेत् इत्यत्र इति उभौ अपि दोषौ प्रसक्तौ। कदा? यदा सार्वधातुक पदानुवृत्तिः न क्रियते तदा। अयमेव आशयः अस्याः पंक्तेः। मध्ये अपवाद न्यायेन हि अतो लोप एव बाध्येत। केन? अपवाद भूतेन अतो येयः इति सूत्रेण अतो लोपः इत्यस्य बाधो भविष्यति। लोपं बाधित्वा यादेशस्य प्राप्ति रूपा अतिप्रसक्तिः अतिव्याप्तिः भविष्यति चिकीर्ष्यात् इत्यत्र। किंच अव्याप्तिर्भविष्यति भवेत् इत्यत्र। तत्र यादेशं बाधित्वा अतो दीर्घो ययि इत्यनेन दीर्घे कृते यादेशस्य प्राप्तिर् न भविष्यति।
तदा भवेत् इत्यस्य रूपस्य सिद्धिरेव न भवितुम् अर्हति। अतः अनयोः अतिव्याप्तिरूपयोः दोषयोः निवारणाय सार्वधातुकपदानुवृत्तिः नितराम् आवश्यकी वर्तते। मध्येपवादन्यायेन हि अतो लोप एव बाध्येत भवेत् इत्यादौ तु परत्वात् दीर्घः स्यात्। चिकीर्ष्यात् इत्यत्र लोपं बाधित्वा यादेशः स्यात्, भवेत् इत्यत्र यादेशं बाधित्वा परत्वात् दीर्घः स्यात्। तो उभयोः स्थाने अनिष्टापत्ति प्रसंगः स्यात्। तद्वारणाय सार्वधातुक पदानुवृत्तिः अत्यन्तम् अपरिहार्या। इदानीं पंक्तेः आशयः सुस्पष्टः संजातः स्यात् इति मन्तव्यं भवतु न। अग्रे झेर्जुस् इति सूत्रे तु कापि व्याख्यातव्या पंक्तिर्नास्ति। उस्य पदान्तात् इति सूत्रे वर्तते पंक्तिः इति प्राप्ते। सूत्रस्य अर्थः कृतः अपदान्तात् अवर्णात् उसी परे पररूपम एकादेशः स्यात्। तो अर्थस्तु व्याख्यात एव पूर्वम्। इति अनेन सूत्रेण प्राप्ते पररूपे प्राप्ते कुत्र भवेयुः इति रूप साधनिका वेलायां भव या उस इत्यस्याम् अवस्थायाम् अपदान्तः यः अकारः या इति आकारः तस्मात् आकारात् उसी परे सति उभयोः पूर्वपरयोः पूर्वः आकारः परः उसी स्थितः उकारः तयोः स्थाने पररूपम् एकादेशः प्राप्तो भवति। इति प्राप्ते पररूपे प्राप्ते सति किं भवति पररूपम्। यदि पररूपं स्यात् तदा तु रूपासिद्धि प्रसंगः भवेयुः इति रूपं न सिद्ध्येत्। तर्हि किं क्रियते किं कर्तव्यं। तत्र समाधानम् उक्तं परत्वात् नित्यत्वाच्च अतो येयः इति प्राच्यः। अत्र प्राचां व्याख्यातॄणां मतं पूर्वम् उच्यते तदनु स्वकीयं विशेषमतं वक्ष्यते ग्रन्थकृता। प्राचां व्याख्यातॄणां मतमस्ति यत् भव या उस इत्यस्याम् अवस्थायां या इति आकारस्य उसः उकारस्य च उभयोः स्थाने गुणः प्राप्तो भवति अद्गुणः इति तं गुणं बाधित्वा उस्य पदान्तात् इति सूत्रेण उभयोः स्थाने पररूपम् एकादेशः प्राप्तो भवति। किंच अतः परः या शब्दः वर्तते भव या उस अतः अतो येयः इति सूत्रेण अतः परस्य या इत्यस्य स्थाने हि आदेशोऽपि प्राप्तो भवति। तत्र उभयोः प्राप्तौ किं विधेयम् हि आदेशो विधेयः अथवा पररूपं विधेयम् इति विचारणायां व्याख्यातृभिः पूर्वैः व्याख्यातं यत् परत्वात् नित्यत्वाच्च अतो येयः इति आदेशः। उस्य पदान्तात् इति सूत्रं षष्ठं वर्तते। अतो येयः इति सूत्रं सप्तमिकं वर्तते। अतः उभयोर्मध्ये अतो येयः इति आदेशः परः अस्ति पररूपं पूर्वम् अस्ति विप्रतिषेधे परं कार्यं
एकदा उभयोः विधानं न संभवति, पररूपे कृते यादेश विधानं न संभवति, यादेशे कृते पररूप विधानं न संभवति। अतः विप्रतिषेधे सति विप्रतिषेधे परम कार्यम इत्यनेन परम यत् तत्किम यादेशः, यादेशः साप्तमिकः परः, पररूपम षष्ठम पूर्वम। अतः पूर्वम पररूपम बाधित्वा परम यत् कार्यम यादेशः सः यादेशः एव भवति, परत्वात् यादेशो भवति। किंच नित्यत्वात् अपि तेषां मतमस्ति। उभयोर्मध्ये नित्यः विधिः वर्तते यादेशः। कः भवति नित्यः? यः अन्यस्मिन् कार्ये अकृते अपि प्रवर्तते किंच कृते अपि प्रवर्तते। तत्र पररूप यादेशयोर्मध्ये यादेशः नित्यः इति मतमस्ति प्राच्याम्। यतोहि यदि पररूपम न भवति भव या उस वर्तते तर्हि पररूपे अकृते तु स्पष्टतया यादेशस्य प्राप्तिः अस्त्येव। अतः परः या शब्दः अस्ति तस्य स्थाने यादेशः भविष्यति। किंच यदि पररूपम कृतम अपि स्यात् तदापि यादेश प्राप्तिरस्ति। पररूपे कृते सति रूपम भविष्यति भव युस्। तत्रापि एक देश विकृत न्यायेन वा य इत्यत्रैव या बुद्धिं कृत्वा अथवा पूर्वान्तवद भावेन पूर्वः यः स्थानी आकारः तद घटितः यः शब्दः या शब्दः तस्य अन्तावयव बुद्धिं एकादेशे पररूपे उकारे कृते सति या बुद्ध्या यु शब्दे या बुद्ध्या यादेशो भविष्यति इति तेषां मतमस्ति। यादेशः पररूपे कृते अपि संभवति, पररूपे अकृते तु संभवत्येव। अतः कृताकृत प्रसंगित्वात् यादेश विधिः नित्यः वर्तते, पररूपम तु अनित्यम वर्तते। यतोहि यादेशे अकृते एव पररूपम संभवति, यादेशे कृते तु पररूपस्य संभवो नास्ति। अतः नित्यत्वात् अपि पररूपम बाधित्वा यादेशो भवति। यादेशे कृते भव इय उस गुणे भवेय उस सम्मेलने भवेयुस् ऋत्वे विसर्गे भवेयुः इति रूपम सिद्ध्यति इति प्राचां व्याख्यातॄणां मतमस्ति। परत्वात् नित्यत्वाच्च अतो येयः इति प्राञ्चः। इति प्राञ्चः इति कथनेन अस्मिन् पक्षे ग्रन्थकारस्य अनभिमतिः प्रतीयते। इदं मतं ग्रन्थकाराभिमतं नास्ति। इदं समाधानं न रोचते ग्रन्थकृद्भ्यः। कस्मान्न रोचते? नित्यत्वात् इति यदुक्तं तत्र मन्ये अनभिमतिः ज्ञातव्या। पररूपे कृतेपि यादेशः भवितुम् अर्हति इति कथनं न रोचते। पररूपे कृते या शब्दस्तु न अवतिष्ठते तर्हि या इत्यस्य यादेशः कथं भविष्यति? भवन्तः वदन्ति यत् एकदेश विकृत न्यायेन या बुद्धिं कृत्वा
अवशिष्टे यकारे या बुद्धिं कृत्वा भविष्यति। तत्र इदं विचारणीयम् यद् एकदेश विकृत न्यायः कदा प्रवर्तते, यदा अर्धान्यूनस्य विकारो भवति। छिन्ने पुच्छे श्वा श्वा भवति, छिन्ने कर्णे श्वा श्वा भवति, परंतु किम छिन्नायां ग्रीवायां अथवा मध्यतः छिन्ने सति श्वा श्वा भवति, तदा तु सः प्राणी एव न भवितुम् अर्हति, कथं श्वा भविष्यति, प्राणलोप एव भवति। यत्र न्यूनः विकारः वर्तते तत्र एकदेश विकृत न्यायः प्रवर्तते। अत्र कियान् विकारः अस्ति, या शब्दस्य आकारस्य पररूप रूपः विकारः अस्ति, तत्र या इति शब्दे कति मात्राः सन्ति, सार्धे द्वे मात्रे स्तः। द्वे मात्रे तु आकारस्य, अर्धमात्रा यकारस्य, सार्धद्वे मात्रे स्तः। तत्र द्वे मात्रे तु विकृते संजाते पर रूपेण, अविकृतस्तु यकारः इति अर्धमात्रैव स्थिता। अत्र तु पंचभागेषु चत्वारो भागाः विकृताः, एक एव भागः अविकृतः। अतः अत्र एकदेश विकृत न्यायः प्रवर्तितुं योग्यो नास्ति। किंच पूर्वान्तवद् भावः उक्तः, पूर्वान्तवद् भावेन यु इत्यत्र या बुद्धिं कृत्वा भविष्यति यादेशः, तत्रापि विचारणीयं यत् पूर्वः स्थानी आकारः तद् घटितः समुदायः शब्दः या शब्दः तो तद या शब्द बुद्धि कर्तव्या कुत्र, पररूप विशिष्टे यु शब्दे, पररूप विशिष्ट शब्दः यु शब्दः, तत्र यु शब्दे या बुद्धि विधातुं शक्यते पूर्वान्तवद् भावेन। पूर्वः यः स्थानी आ इति, तद् घटितः समुदायः या इति, तस्य या इत्यस्य अन्तावयवः कः, एकादेशः उ इति। एवं च यु इति शब्दे या शब्द बुद्धिः विधातुं शक्यते। विधीयताम् यु इत्यत्र या शब्द बुद्धौ संजातायाम् अपि यादेशः भविष्यति, कस्य, यु इत्यस्य। तो यु इत्यस्य स्थाने यादेशे कृते किं रूपं भविष्यति, भवेय स, भवेय स। तदा किं भवेयुः इति रूपस्य साधना सिद्धिर्वा भवितुं शक्यते न, भवेयुः इति रूपस्य सिद्धिर्नास्ति। अतः अस्मिन् पक्षे ग्रंथकृतः अरुचिः अस्ति। एतत् समाधानम् अस्वीकृत्य ग्रंथकृता उक्तम् स्वकीयं समाधानं तत् किं, यद्यपि अन्तरंगत्वात् पररूपं न्याय्यम्। किंच अयमपि विषयः विचारणायाः कृते वर्तते यत् परत्वात् नित्यत्वाद् वा भवति इ आदेशः इति भवद्भिः उक्तम्, किन्तु परात् नित्यं बलवत् भवति, नित्यात् अपि
अंतरंगम बलवत्तरम भवति। अत्र यद्यपि यादेशः परः अस्ति नित्यो वा अस्ति तथापि तदपेक्षया अधिकं बलवत् वर्तते पररूपम कस्मात् कारणात् अंतरंगत्वात्। उभयोः मध्ये पररूप यादेशयोर् मध्ये पररूपम अंतरंगम अस्ति, यादेशः बहिरंगः अस्ति। कस्मात् यादेशः बहिरंगः कस्माच्च पररूपम अंतरंगम इति विचारणीयम्। पररूपम यत् कार्यं तत् अंगाधिकार बहिर्भूतम्। अत्र अंगस्य अपेक्षा नास्ति। अतो ययः इति कार्यम् अंगाधिकारस्थं तत्र अंगापेक्षा वर्तते। अंगसंज्ञायां च प्रकृतेः प्रत्ययस्य च उभयोः अपेक्षा भवति। प्रत्यये परतः प्रकृत्यादेः अंगसंज्ञा विहिता अस्ति। यह प्रत्ययः यस्मात् क्रियते तस्मिन् प्रत्यये परे तदादि प्रकृत्यादि शब्द स्वरूपम अंगसंज्ञं भवति इति अंगसंज्ञा विधायकस्य सूत्रस्य यस्मात् प्रत्यय विधिस् तदादि प्रत्ययंगम इत्यस्य अर्थो विद्यते। तो अंगाधिकारस्थस्य अतोयेयः इत्यस्य प्रकृति प्रत्ययो भय सापेक्षत्वात् बहिरंगत्वम् पररूपस्य प्रकृतेः अनपेक्षणात् अंतरंगत्वम्। अत्र तु प्रकृतेः अपेक्षा नास्ति। उसी इति प्रत्यये परे अपदान्तस्य अकारस्य पररूपम भवति। तो प्रकृति अनपेक्षणात् पररूपम अंतरंगम प्रकृति प्रत्ययो भय सापेक्षत्वात् यादेशः बहिरंगः। अतः बहिरंगम यादेशं बाधित्वा अंतरंगत्वात् पररूपम एव न्यायतः उचितम् न्याय्यम्। न्यायात् अनपेतम न्याय्यम्। अनपेते अर्थे यत् प्रत्ययान्तम न्यायतः युक्तम किम पररूपम। पररूपे कृते सति तु रूप सिद्धिर नास्ति। अतः पररूपम बाधित्वा अतो येयः इति यादेशः कथम भविष्यति इत्यर्थम उपायः चिन्तनीयः। सः उपायः कः? तत्र उपायः उच्यते तथापि तथापि इत्यनेन उपायः उच्यते। यद्यपि इत्यनेन शंका कृता अंतरंगत्वात् पररूपम एव उचितम पररूपे कृते सति रूप सिद्धिर नास्ति। अतः रूप सिद्ध्यर्थम कः उपायः अवलंबनीयः इति समाधीयते। तथापि यास इत्येतस्य इय इति व्याख्येयम्। अतो येयः इति सूत्रस्य पूर्वं या व्याख्या उक्ता तद् भिन्ना व्याख्या स्वीकर्तव्या। सा च भाष्य सम्मतैव। सा व्याख्या का? अतो येयः इत्यत्र अतो यास यः इत्येवं पदच्छेदः कार्यः। अतः अस्मात् पर ह्रस्वात् अकारात् परस्य यास इत्यस्य यास इति षष्ठ्यन्तं वर्तते षष्ठी लुप्ता वर्तते। यथा या इत्यत्र षष्ठी लुप्ता आसीत् तथैव यास इत्यत्रापि लुप्त षष्ठ्यन्तं पदम् अस्ति यास इति। तो यास अर्थात यासः स्थाने यः आदेशो भवति। अतः परः यः यास इति शब्दः तस्य स्थाने यादेशः कर्तव्यः इति सूत्रस्य अर्थः क्रियताम्। तेन किं भविष्यति? भव यास उस इत्यस्याम् अवस्थायां सकार लोपोपि प्राप्तः लिंगः सलोपो अनन्त्यस्य इत्यनेन।
अतो येयः इत्यनेन यासः स्थाने इ आदेशोऽपि प्राप्तः। तत्र सकारलोपं बाधित्वा यासः स्थाने इय क्रियताम्। यदि सर्वत्र सकारलोप एव भविष्यति तदा यासः स्थाने इय कुत्र भविष्यति? अतः सकारलोपं बाधित्वा अपवादत्वात् निरवकाशत्वात् यासः स्थाने इय कर्तव्यः। तत्र तु पररूपस्य प्राप्तिरेव नास्ति। पररूपं तु सकारलोपे कृते प्राप्तं भवति। अस्माभिः सकार सत्वे एव सलोपं बाधित्वा यासः स्थाने यादेशः कर्तव्यः। भव यास उस इत्यस्यां दशायाम् एव यासः स्थाने उस्मिन् यासः स्थाने इय विधेयः। तर्हि भव इय उस सम्मिलने भवेयुः श्रुत्वे विसर्गे भवेयुः इति रूपं साधयितुं शक्यते। इदं समाधानं ग्रन्थकृत सम्मतम् अस्ति। तथापि यास इत्येतस्य इय इति व्याख्येयम्। अस्यां व्याख्यायाम् अतो येयः इति सूत्रे पदच्छेदः कार्यः, अतः यास इय। यास इति लुप्त षष्टिकं पदमस्ति, परन्तु अत्रापि प्रश्नः अस्ति, यदि यास इय इति पदच्छेदः क्रियते तदा येयः इति रूप सिद्धि कथं भविष्यति? येयः यास इय इत्यत्र यास इति सकारस्य पदान्तत्वात् ससजुषोरि इति ऋत्वे कृते यार इयः रेफस्य भो भगो अघो अपूर्वस्य योषि इति यत्वे कृते याय इयः यकारस्य लोपः शाकल्यस्य इति लोपे कृते या इयः इति रूपं जायते। अत्र या इति आकारस्य इयः इति इकारस्य आद्गुणः इति गुणः प्राप्तो भविष्यति, किन्तु पूर्वत्र सिद्धम् इत्यनेन यलोपस्य असिद्धत्वात् यथा हर इह इत्यत्र तथा अत्र गुणः भवितुं नार्हति। यकारलोपस्य असिद्धत्वे यकारस्य व्यवधानात् गुणाभावे येयः इति सूत्रस्थं रूपं तु साधयितुं न शक्येत। तर्हि कथम् उच्यते यास इयः इति पदच्छेदः? तत् समाधीयते एवं अतो येयः इत्यत्र तु संधिः आर्षः। आर्षः ऋषिकृतः प्रयोगः अस्ति। अत्र ऋषि प्रयोगात् संधिः गुणसन्धिः स्वीकर्तव्यः। यद्यपि अलोपस्य असिद्धत्वात् गुणः प्राप्तो नास्ति, तथापि ऋषि प्रयोगात् आर्ष प्रयोगात् अयं संधिः स्वीक्रियते। भाष्यकृता तु अतो यास यः अतो या यः इत्येवं प्रकारकम् एव सूत्रं स्वीकृतं वर्तते। अतो या यः तत्र गुणः न कृतः। यदि गुणः अस्ति तर्हि आर्षः प्रयोगः अस्ति, अथवा गुणरहितः अतो या यः इत्येव प्रयोगः स्वीकर्तव्यः। एवं सति कोऽपि दोषो नास्ति। एवं च सलोपस्य अपवाद इय सलोपं बाधित्वा सर्वत्र यास इत्यस्यैव इ आदेशः करिष्यते। एवं स्वीकृते सति पूर्वं यत् उक्तं सकारद्वयस्य निवृत्तिः तत्रापि परिवर्तनं विधेयम्। इदानीं तु उच्यते सकारं बाधित्वा इ आदेशो सकारलोपं बाधित्वा इ आदेशो भविष्यति। पूर्वम् उक्तं सकारद्वयस्य लिङ्गः सलोपोऽनन्त्यस्य इत्यनेन निवृत्तिः युगपत् एव संजाता। तत्र सकारद्वयस्य निवृत्तिः न भविष्यति। लिङ्गः सलोपोऽनन्त्यस्य इत्यनेन केवलं सुटः सकारस्य लोपो भविष्यति। यासः सकारस्य तु लोपो नास्ति। लोपं बाधित्वा पूर्वमेव इ आदेशः। अनन्तरम् अवशिष्टस्य सुटः सकारस्य लिङ्गः सलोपोऽनन्त्यस्य इत्यनेन लोपो भविष्यति। इत्येवं
अत्र सूत्रे या पंक्तिः आसीत् सापि व्याख्याता इदानीं विधिलिङ् लकार प्रक्रियायां यस्मिन् यस्मिन् सूत्रे याः याः व्याख्यातव्याः पङ्क्तयः आसन् ताः ताः व्याख्याता इदानीम् अग्रे अग्रिमे पाठे अस्माभिः आशीर्लिङ् लकार प्रयोगाः साधयिष्यन्ते। ओम शांति शांति शांति।